विश्वस्याभिनवोन्मेषान् दिव्यवाचा विवृण्वति सेयं साप्ताहिकी सद्भिः सेव्यतां संवितन्वति। सुरभारती समुपासकाः प्रियाः श्रोतारः, भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। आकाशवाण्याः संस्कृत साप्ताहिकीति श्रव्य संस्कृत पत्रिकायाः नूतनम् अङ्कम् आदाय पुनरेकदा उपस्थितः अस्मि अहम् दिव्यानन्द झा। प्रियाः श्रोतारः, अद्य दुराग्रह ग्रहीलानां स्वभाव विषयकम् एकं सुभाषितं प्रस्तौति सुमधुरेण स्वरेण मम सहयोगी रूपलाल शर्मा। श्रूयतां भवद्भिः। अज्ञः सुखमाराध्यः सुखतरम् आराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धम् ब्रह्मापितं नरं नरं जयति ब्रह्मापितं नरं नरं जयति। अर्थात जो मनुष्य कुछ न जानता हो अर्थात मूर्ख हो, उसको कोई विद्वान मनुष्य सरलता से कुछ समझा सकता है अर्थात प्रसन्न कर सकता है, और दूसरा उसको जो बहुत जानने वाला है अर्थात विशेषज्ञ है, उसको भी अनायास ही अपनी बात समझाई जा सकती है। परंतु जो मनुष्य लेश मात्र ज्ञान को प्राप्त कर यह समझता है कि वो बहुत कुछ जानता है, ऐसे दुर्विदग्ध मनुष्य को तो सृष्टिकर्ता भगवान ब्रह्मा स्वयं भी कुछ नहीं समझा सकते, तो साधारण मनुष्य का तो सामर्थ्य ही क्या है। अहो साधु उक्तम्। मित्राणि, अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः लयतालपूर्वकं प्रस्तौति श्री हरिशरणाष्टकम्। ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणम् मम दीनबन्धो। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलम् विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणम् मम दीनबन्धो। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव
तस्मात् त्वमेव शरणम् मम दीनबन्धो तस्मात् त्वमेव शरणम् मम दीनबन्धो। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिक्यः वार्ताः आदाय उपस्थितः अस्ति अस्मदीया सहयोगिनी सुषमा कुमारी। अशेष देशे अन्ताराष्ट्रिय योग दिवसः आमानितः। प्रधानमन्त्रिणा नरेन्द्र मोदिना न्यूयॉर्क देशे संयुक्त राष्ट्र मुख्यालये समारोहे एकस्मिन् भागं निर्वक्षितम्। प्रधानमन्त्रिणा मोदिना अमेरिका देशे स्वास्थ्य शिक्षा प्रविधि अर्थ जगतः विशेषज्ञैः साकं सम्भाषणं विहितम्। रक्षामन्त्रिणा राजनाथ सिंहेन नौसेना प्रमुख एडमिरल आर हरिकुमारेण साकं INS विक्रान्ते जलपोते योगाभ्यासः विहितः। प्रधानमन्त्रिणा नरेन्द्र मोदिना भव्य स्वागतः अमेरिका देशे विहितः। अवसरेऽस्मिन् प्रधानमन्त्रिणा प्रोक्तं यत् भारत अमेरिका विश्व कल्याण शान्ति स्थिरता समृद्धये च मिलित्वा कार्याचरणाय वचनबद्धौ स्तः। तत्र जो बाइडेन मोदिनः मध्ये द्विपक्षीय वार्ता अपि सञ्जाता। राष्ट्रपतिना द्रौपदी मुर्मु वर्येण राष्ट्रपति भवने गत प्रवर्तमान वर्षाय च राष्ट्रिय फ्लोरेंस नाइटिंगेल पुरस्काराः वितरिताः। केन्द्रीय शिक्षा मन्त्रिणा धर्मेन्द्र प्रधानेनोक्तं यत् G20 शिक्षा कार्य समूहस्य चतुर्थ उपवेशनस्य वैश्विक शिक्षा क्षेत्रे दीर्घावधि प्रभावः परिलक्षयिष्यति। श्रुताः अस्माभिः साप्ताहिक्यः वार्ताः। मान्याः श्रोतारः, अद्य ज्ञान विज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते श्री जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य दर्शन योग विभागयोः अध्यक्षाः शास्त्रिणः कौशलेन्द्र दास महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति शास्त्री महाभागानां विचारान्। अद्य अस्माभिः सह आकाशवाण्यां समुपस्थिताः सन्ति श्री जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य दर्शन योग विभागयोः अध्यक्षाः शास्त्रिणः कौशलेन्द्र दास वर्याः। आचार्याः, सुस्वागतम् अत्र भवताम्। सर्वेभ्यः श्रोतृभ्यः नमस्कारः। आचार्याः, सर्वप्रथमम् अस्मदीय श्रोतृजनान् विज्ञापयन्तु श्री जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य पठन पाठनस्य गौरवमयीं विशेषां संस्कृतिम्। राजस्थान प्रदेशे संस्कृत भाषायाः संस्कृत शिक्षणस्य शास्त्राणाम् अध्ययनस्य च संवर्धनार्थं प्रसाराय प्रचाराय च राजस्थान सर्वकारेण यदा श्री भैरोसिंह शेखावतः राजस्थानस्य मुख्यमन्त्री आसीत् तदानीं 98-ऊनविंशतितमे ईस्वीये वर्षे राजस्थान संस्कृत विश्वविद्यालयः संस्थापितः। तत् अहं विज्ञापयामि श्रोतृभ्यः यत् राजस्थानं वस्तुतः संस्कृत भाषायाः उर्वरा भूमित्वेन विज्ञायते सर्वैः संस्कृत जनैः। अत्र महाकवि माघस्य इतिहासः वर्तते, ब्रह्मगुप्तस्य इतिहासः वर्तते, पंडित श्री मथुरानाथ शास्त्रिणः इत्यादि बहवः विद्वांसः अत्र बभूवुः। अत्र प्रायः सर्वेष्वेव मण्डलेषु संस्कृत महाविद्यालयाः सन्ति, संस्कृत विद्यालयाश्च सन्ति। तत्र राजस्थान प्रदेशः तत्र संस्कृत संवर्धनार्थम् अग्रणी वर्तते इति अत्र अयं हेतुः वर्तते। अत्र राजस्थान संस्कृत विश्वविद्यालयः तु वर्तते एव, अत्र संस्कृत शिक्षायाः प्रसारार्थं स्वतन्त्र संस्कृत शिक्षा विभागोऽपि वर्तते। एवमेव राजस्थान संस्कृत अकादमी अपि वर्तते। इदानीं सद्यः एव सर्वकारेण उद्घोषितः यत् वैदिक अध्ययन बोर्डस्य संस्थापनापि राजस्थान सर्वकारेण इदानीं क्रियते। अतः वस्तुतः संस्कृत भाषायाः तत्र प्रचारः प्रसारश्च अस्माकं राजस्थान प्रदेशे सर्वैः अनुभूयते। बहवः जनाः संस्कृतं पठन्ति, पाठयन्ति च, महान्तः विद्वांसः अस्मिन् प्रदेशे सन्ति। आचार्याः, भवन्तः स्वकीये विश्वविद्यालये नूतन शिक्षा नीतेः परिपालनं कथम् आचरन्ति संस्कृतस्य समुन्नतये?
नूतन शिक्षा नीतिः इयं स्वागतार्हा वर्तते। अत्र अस्माकं जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालये नूतन शिक्षा नीत्यनुसारं पाठ्यक्रमाणां निर्माणादिकं प्रचलति। तर्हि इदानीम् ऐषमः एव राजस्थान संस्कृत विश्वविद्यालये तत्र नूतनः अयं पाठ्यक्रमः प्रारब्धः। तत्र शास्त्री आचार्य परीक्षयोः साकं विद्यार्थिनः यदि वाञ्छन्ति यत् BA संस्कृत MA संस्कृत इत्यपि कर्तुं वाञ्छन्ति तदा तदपि अस्माकं विश्वविद्यालये कर्तुं ते विद्यार्थिनः शक्नुवन्ति। एवमेव विश्वविद्यालयस्य अनुसन्धान केन्द्रे तत्र ये शोधविषयाः सन्ति तान् शोधविषयान् अस्माभिः नूतन शिक्षा नीत्यनुसारम् एव अस्माभिः क्रियते। यतः तत्र तेषु कथं तत्र संस्कृत भाषायाः प्रचारः स्यात्, योगशास्त्रस्य कथम् आधुनिक पाठ्यक्रमेण सह संयोजनं करणीयम् इत्यादि बहवः विषयाः सन्ति। तत्र आधुनिक शिक्षा नीत्यनुसारं ये आधुनिक विषयाः सन्ति राजनीतिशास्त्रं, विज्ञानं, हिन्दी, आङ्ग्लभाषा, अर्थशास्त्रम् इत्यादीनि नूतनानि आधुनिकानि यानि शास्त्राणि सन्ति तेषां शास्त्राणाम् अध्ययनमपि अस्माकं विश्वविद्यालये सत्वरमेव तत्र तेषां पाठ्यक्रमः तेषाम् अध्ययनम् अध्यापनं च प्रारप्स्यति। एवमेव तत्र ये MH BH शास्त्री शिक्षाशास्त्री तत्र शिक्षाचार्य इत्यनयोः पाठ्यक्रमयोः अपि नूतन शिक्षा नीत्यनुसारं तत्र पाठ्यक्रमे परिवर्तनम् अस्माकं विश्वविद्यालयस्य अध्ययनमण्डलेन कृतम्। आचार्याः विदेशेषु ये भारतप्रेमी जनाः सन्ति ते कथं संस्कृतस्याध्ययनं प्रति प्रेरिताः भवेयुः इति विषये को अस्ति भवतां विचारः? सत्यमस्ति, ये तत्र विदेशेषु भारतप्रेमिणः तत्र निवसन्ति, भारतप्रेमी जनाः तत्र निवसन्ति। वस्तुतः ऑनलाइन माध्यमेन तैः साकं ममापि तत्र सम्पर्कादिकं यदा मया सह जातं तदा ते उक्तवन्तः यत् ते संस्कृतं पठितुं वाञ्छन्ति, अस्माकं भारतीयां संस्कृतिं ज्ञातुं वाञ्छन्ति। तदे कथं संस्कृतशास्त्राणां परम्परा अस्ति, स्ट्रक्चर इति अस्ति अस्माकं शास्त्राणां, वेदेषु किमस्ति, रामायणे किमस्ति, महाभारते किमस्ति, 18 पुराणेषु तत्र के विषयाः तत्र वर्तन्ते इति ये तत्र वैदेशिकाः भारतीयाः सन्ति, वैदेशिकाः अपि सन्ति, न केवलं विदेशेषु ये निवसन्तः भारतीयाः अपि तु वैदेशिकाः अपि सन्ति, तेऽपि संस्कृतं पठितुं वाञ्छन्ति। अतः अस्माभिः मन्ये तत्र अयं प्रयत्नः करणीयः यत् अस्माभिः सम्भूय समाजेन संस्कृतविद्भिः सर्वकारेण च सम्भूय ऑनलाइन पाठ्यक्रमाः यदि भवन्ति, यदि प्रचलन्ति, विभिन्नाः विश्वविद्यालयाः यदि ऑनलाइन पाठ्यक्रमान् तत्र प्रचालयन्ति तर्हि तत्र केन्द्रीय संस्कृत विश्वविद्यालयो वा भवेत्, राजस्थान संस्कृत विश्वविद्यालयो वा भवेत्, संस्कृताकादम्याः सन्ति, मन्ये सर्वैः संस्कृत शिक्षा संस्थानैः तत्र ऑनलाइन पाठ्यक्रमाः यदि प्रचार्यन्ते तदा मन्ये तत्र ये विदेशेषु भारतीयाः सन्ति, वैदेशिकाः सन्ति, ते संस्कृतं संस्कृतिं च पठितुं शक्नुवन्ति। आचार्याः भवद्भिः संस्कृत सम्पोषणाय अहर्निशं कार्याणि क्रियन्ते। आकाशवाण्याम् अस्य विशेष संवादाय भवद्भ्यः धन्यवादाः। नमो नमः। धन्यवादाः। अहं धन्योऽस्मि। सर्वेभ्यः श्रोतृभ्यः भूयो भूयो नमांसि। प्रोफेसर कौशलेन्द्र दास शास्त्री महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृत समाराधकाः आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीय सहयोगी पुरुषोत्तम शर्मा। केन्द्रीय संस्कृत विश्वविद्यालयस्य देवप्रयागस्थे श्री रघुनाथ कीर्ति परिसरे गुरुवासरे स्वामी करपात्रे महाराज वेदशास्त्रानुसन्धान केन्द्रम् उद्घाटितम्। अत्रावसरे उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी, विश्वविद्यालयस्य कुलपतयः, अन्ये च विद्वांसः उपस्थिताः आसन्। उत्तराखण्ड संस्कृत विश्वविद्यालयस्य 10मः दीक्षान्त समारोहः विगते शनिवासरे समायोजितः। अत्रावसरे उत्तराखण्डस्य राज्यपालः, दिल्लीस्थस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः, अन्ये च गणमान्याः उपस्थिताः आसन्। केन्द्रीय संस्कृत संस्कृति विकास संस्थानेन मध्यप्रदेशस्य मऊ जनपदस्थेन रामवचन सिंह महिला महाविद्यालयेन च नवमान्तराष्ट्रिय योग दिवसम् अवलम्ब्य द्विदिवसीया अन्ताराष्ट्रिया संगोष्ठी आयोजिता। अस्यां संगोष्ठ्याम् एक विश्वाय एक परिवाराय च योगः इति विषये चर्चा अभवत्। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, अद्य वयम् एकां बालकवितां शृणुमः बालमनोवल्लरी प्रभागे।
मधुरेण स्वरेण च तां प्रस्तौति मम सहयोगिनी साधना शर्मा। बालाः कथं सन्ति? अद्य अहम् एकां कवितां स्वीकृत्य पुनः भवतां समक्षे उपस्थिता अस्मि। कवितायाः शीर्षकः अस्ति उद्याने किं भवति। कुत्र त्वं गच्छसि, कुत्र त्वं गच्छसि, उद्यानं गच्छामि, उद्यानं गच्छामि, तत्र किं पश्यसि, तत्र किं पश्यसि, पुष्पवाटिकां पश्यामि, पुष्पवाटिकां पश्यामि, दृष्ट्वा किं करोषि, दृष्ट्वा किं करोषि, भ्रमणं करोमि, भ्रमणं करोमि, तेन किं जायते, तेन किं जायते, आरोग्यं वर्धते, आरोग्यं वर्धते, कुत्र त्वं गच्छसि, उद्यानं गच्छामि, उद्यानं गच्छामि। अहो रुचिकरा बालकविता। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी सिन्धी भाषा संगमम्। प्रथमं वाक्यमस्ति भारतस्य दक्षिण भागे केरलमस्ति। पहला वाक्य है भारत के दक्षिण भाग में केरल राज्य है। सिंधी में भारत के दक्षिण भाग में केरल राज्य आहे। द्वितीयं वाक्यमस्ति अस्य राजधानी तिरुवनंतपुरम अस्ति। दूसरा वाक्य है इसकी राजधानी तिरुवनंतपुरम है। सिंधी में हिणजी राजधानी तिरुवनंतपुरम आहे। तृतीयं वाक्यमस्ति अस्य पश्चिम भागे अरब सागरः अस्ति। तीसरा वाक्य है इसके पश्चिम भाग में अरब सागर स्थित है। सिंधी में हिणजी पश्चिम भाग में अरब सागर आहे। चतुर्थं वाक्यमस्ति पूर्व भागे वन संपदा पूर्णाः पर्वताः सन्ति। चौथा वाक्य है पूर्व भाग में वन संपदा से परिपूर्ण पर्वत स्थित है। सिंधी में पूर्व भाग में वन संपदाओं में पूरो पर्वत आहे। पंचमं वाक्यमस्ति केरल इति ईश्वरस्य स्वभूमिः अपि कथ्यते। पांचवा वाक्य है केरल को ईश्वर की अपनी भूमि भी कहा जाता है। सिंधी में केरल के ईश्वर जी पेंजी भूमि चयो वेन्दोआ। धन्यवादाः। संस्कृत भाषया सह सिन्धी भाषायाः अयं संयोगः स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। मित्राणि, इदानीम् अन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानाम् उल्लेखो विधीयते। जून मासस्य 23 दिनाङ्के आसीत् शिक्षाविदः भारतीय जनसंघ संस्थापकस्य च डॉक्टर श्यामा प्रसाद मुखर्जिनः पुण्यतिथिः। अस्मिन्नेव मासे 24 दिनाङ्के चन्देलगढराज्ञ्याः वीराङ्गनायाः दुर्गावत्याः स्मृतिदिवसः अपि आमान्यते। जून मासस्य 22 दिनाङ्के भारतस्य प्रसिद्ध कविषु अन्यतमस्य जगन्नाथदास रत्नाकरस्य पुण्यतिथिः आमानिता। अस्मिन्नेव दिवसे प्रसिद्धस्य बौद्ध विदुषः समाजोन्नायकस्य लेखकस्य पालीभाषायाः च मूर्धन्य विदुषः भदन्त आनन्द कौसल्यायनस्य अपि पुण्यतिथिः आमानिता। सहृदयाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति संस्कृतसाप्ताहिकी sanskritsaaptaahikee@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।